शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्याये सर्वविघ्नोपशान्तये। यस्य धृतवक्त्राद्या पारिषद्या परशदं विघ्नं निघ्नन्ति सततं विश्वक्सेनं तमाश्रये। व्यासं वसिष्ठनप्तारं शक्ते पौत्रमगल्मषं पराशरात्मजं वन्दे शुकतातं तपोनिधिं। व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः। अविकाराय शुद्धाय नित्याय परमात्मने सदैकरूपरूपाय विष्णवे सर्वजिष्णवे। यस्य स्मरणमात्रेण जन्म संसारबन्धनात् विमुच्यते नमस्तस्मै विष्णवे प्रभविष्णवे। ॐ नमो विष्णवे प्रभविष्णवे। श्रीवैशम्पायनोवाच। श्रुत्वा धर्मानशेषेण पावनानि च सर्वशः युधिष्ठिरश्चान्दनवं पुनरेवाभ्यभाषितां। श्रीयुधिष्ठिरोवाच। किमेकं दैवतं लोके किं वाप्येकं परायणं सुबन्धकं कमर्चन्द प्राप्नुयुर्मानवा शुभं। को धर्म सर्वधर्माणां भवतः परमो मदः किं जगन्मुच्यते जन्तुर्जन्म संसारबन्धनात्। श्रीभीष्मोवाच। जगत्प्रभुं देवदेवम् अनन्तं पुरुषोत्तमं स्तुवन् सहस्रेण पुरुषः सततोदितः। तमेव चार्चयन्नित्यं भक्त्या पुरुषमव्ययं ध्यायन् स्तुवन् नमस्यञ्च यजमानस्तमेव च। अनादिनिधनं विष्णुं सर्वलोकमहेश्वरं लोकाध्यक्षं सुवनित्यं सर्वदुःखाधिको भवेत्। ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनं लोकनाथं महद्भूतं सर्वभूतभवोद्भवम्। एष मे सर्वधर्माणां धर्मो दिगतमो मदः। यद्भक्त्या पुण्डरीकाक्षं सभैरर्चेन्द्र सदा। परमं यो महतेज परमं यो महतभः परमं यो महद्ब्रह्म परमं यो परायणं। पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलं दैवतं देवतानां च भूतानां यो वै पिता। यदा सर्वाणि भूतानि भवन्त्यान्तिकागमे यस्मिन् च प्रलयं यान्ति पुनरेव कक्षये। तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णुनाम सहस्रं विष्णु पापवापकम्। यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये। ऋषिर्नानासहस्रस्य वेदव्यासो महामुनिः छन्दोनुष्टुप् तदा देवो भगवान् देवकीसुतः। अमृतां शुद्भवो बीजं शक्तिर्देवकीनन्दनः त्रिसामाहृदयं तस्य शान्त्यर्थे विनियोज्यते। विष्णुं जिष्णु महाविष्णुं प्रभु विष्णु महेश्वरम् अनेकरूपदैत्यानां नमामि पुरुषोत्तमम्। अस्य श्री विष्णु दिव्यसहस्रनाम स्तोत्र महामन्त्रस्य श्री वेदव्यासो भगवान् ऋषिः अनुष्टुप् छन्दः श्री महाविष्णु परमात्मा श्रीमन्नारायणो देवता। अमृतांशुद्भवो भानुरिति बीजं देवकीनन्दन सक्षेति शक्तिः उद्भवक्षोभणो देव इति परमो मन्त्रः। शङ्खपृन्दकी चक्री इति कीलकं शार्ङ्गधन्व गदाधर इत्यस्त्रं रथाङ्गपाणिरक्षोभ्य इति नेत्रं त्रिसामसामकसामिति कवचम् आनन्दं परब्रह्मेति योनिः हृदयसुदर्शनकाल इति दिग्बन्धः। श्रीविश्वरूप इति ध्यानं। श्रीमहाविष्णुप्रीत्यर्थे सहस्रनाम जपे विनियोगः। ध्यानं क्षीरोदनप्रदेशे शुचिमणिविलसैकते मुक्तिकानां मालाक्लुप्ता संसस्फटिकमणिदिभिर्मुक्तिर्मण्डिताङ्गः शुभ्रैरभ्रैरतभरैरुपरि विरचितैर्मुक्तपीयूषवर्षैः आनन्देन पुनीयादरिनलिनगदाशङ्कपाणिर्मुकुन्दः। भूपादौ यस्य नाभिर्विदसुरेन्द्रचन्द्रसूर्यचनेत्रे कर्णाभश शिरोदुर्मुखमभिदहनो यस्य वास्यमब्धिः अन्तस्यं यस्य विश्वं सुरेन्द्रगोभोगि गन्धर्वदैत्यैः चित्रं रम्यमदे तं त्रिभुवनभूषं विष्णुमीशं नमामि। ॐ नमो भगवते वासुदेवाय। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशम् विश्वाधारं गगनसदृशमेकवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिहृदयानगम्यं वन्दे विष्णुं बाबरं सर्वलोकैकनाथं मेघश्यामं पीतकौशिवासं श्रीवत्साङ्गकौसुभोद्भासिताङ्गं पुण्योपेतं पुण्डरीकायदक्षं विष्णुं वन्दे सर्वलोकैकनाथं। नमः समस्तभूतानाम् आदिभूताय भूपृते अनेकरूपरूपाय विष्णवे प्रभुष्णवे। सशङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसिरुवीक्षणं सकारवक्षस्थलशोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजं। छायायां पारिजातस्य हेमसिंहासनोपरि आसीनमद्भुतश्यामं आयताक्षमलङ्कृतं चन्द्रायनं चतुर्बाहुं श्रीवत्साङ्गितवक्षसं रुक्मिणी सत्यभामाभ्यां सहितं कृष्णमाश्रये। ॐ नमो भगवते वासुदेवाय। ॐ विश्वस्मै नमः। ॐ विश्वं विष्णु वषट्कारो भूतभव्यभ प्रभुः भूतकृद्भूतभृद्भावो भूतमावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्यय पुरुष साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदां नेता प्रधान पुरुषेश्वरः नारसिंह बभु श्रीमन् केशवः पुरुषोत्तमः सर्वशर्वशिवस्थानोद्भूतानि निधिरव्ययः सम्भवो भावनो भर्ता प्रभ प्रभुरीश्वरः स्वयंभूशंभुरादित्य पुष्कराक्षो महासुनः अनादिनिधनो दादा विदा दादादुरुत्तमः अप्रमेयो ऋषिकेश पद्मनाभो अमरप्रभुः विश्वकर्मा मनुष्यष्टविष्टस्तविरोधुरः अग्राहेशाश्वत कृष्ण लोहिताक्ष प्रदर्तनः प्रभुदस्तिकगुप्ताम पवित्रमङ्गलं परम् ईशान प्राणद प्राणदेश प्रजापतिः हिरण्यगर्भो भूगर्भो माधव मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमक्रमः अनुत्तमो दुरादश कृतरात्मवान् सुरेश शरणं शर्म विश्वरेदा प्रजाभवः अह संवत्सरो वेल प्रत्यय सर्वदर्शनः अज सर्वेश्वर सिद्ध सिद्धि सर्वाधिरच्युतः वृषाकपिरमे आत्मा सर्वयोगविनिसृतः वसुर्वसुमना सत्य समात्मा संहिता समः अमोघ पुण्डरीकाक्षोपशकर्मा वृषाकृतिः रुद्रभौ शिरोबभ्रू विषयोनिशुचिश्रवाः अमृतशाश्वतस्थानुर्वरारोह महातपाः सर्वगः सर्वविद्वानु विश्वक्सेनो जनार्दनः वेदो वेदविदं वेङ्गो वेदाङ्गो वेदवित्कविः लोकाध्यक्ष सुराध्यक्षो धर्माध्यक्ष कृताकृतः चतुरात्मा चतुर्भ्युः चतुर्दंश चतुर्भुजः प्राजिष्णुर्भोजनं भोक्ता सखिष्णु जगदादिजः अनको विजयो जेदा विश्वयोनि पुनर्वसुः उपेन्द्रो वामन प्रांशुरमोघ शुचिरुर्जितः अधीन्द्र संग्रह सर्गो धृतात्मा नियमो यमः वेद्यो वैद्य सदा योगी वीरः माधवो मधुः अधीन्द्रियो महामायो महोत्साहो। महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिर्देश बपु श्रीमान् अमेयात्मा महाधृतिर् माहिषासो महीभर्ता श्रीनिवास सदाङ्गतिः अनिरुद्धसुधानन्दो गोविन्दो गोविदाम्पतिः मरीचिर्दमनो हंस सुवर्णो भुजगोत्तमः हिरण्यनाभ सुतपा पद्मनाभ प्रजापतिः अमृत्यु सर्वदृसिंह सन्दादा सन्धिमान् स्थिरः अजो दुर्मर्शनशासा विश्रुतात्मा सुरारिः गुरुर्गुरु तमोदमो सत्य सत्यपराक्रमः निमिषो निमिषस्रग्वी वाजस्परिदुदारदीः अग्रणी ग्रामणी श्रीमान् न्यायो नेता समीरणः सहस्रमूर्ता विश्वात्मा सहस्राक्ष सहस्रपाद आवर्तनो निवृतात्मा संवृत संप्रमर्दनः अह संवर्त गोपग्निरनिरोधरणीधरः सुप्रसाद प्रसन्नात्मा विश्वदृक् विश्वभिक् भुभुः सत्कर्ता सत्कृत साधु जघ्नो नारायणो नरः असंख्येयो प्रमेयात्मा विशेषकृच्युजिः सिद्धार्थ सिद्ध संकल्प सिद्धिद सिद्ध साधनः वृषाकी वृष भूवृषो वृष पर्वा वृषोदरः वर्धनो वर्धमानस्य विविध सुधिसागरः सुभुजो दुर्धरो महेन्द्रोपसदोपसगो नैकरूपो बृहद्रूप शिपिष्टप्रकाशनः ओजसेजो दुदिधर प्रकाशात्मा प्रतापनः हृदस्पष्टाक्षरो मन्त्रचन्द्रं शुर्भास्करद्युतिः अमृतांशुद्भवो बीजं सत्य शशबिन्दु सुरेश्वरः औषधं जगदस्येतु सत्यधर्मपराक्रमः भूतभव्य भवन्नाद पवन पावनो नलः कामः कामकृकान्त काम काम प्रदप्रभुः युगाधिकृत्युगावर्तो नैकमायो महाशनः अदृश्यो व्यक्तरूपस्य सहस्रनन्दजित् इष्टो विशिष्टशिष्टेशगणी लक्षो वृषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः अच्युतप्रद प्राण प्राणदो वासवानुजः अभानिन्द्रदिष्टान प्रमित प्रतिष्ठितः स्कन्द स्कन्द धरो दुर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानुरादिदेव पुरन्दरः अशोकस्तार निस्तार शूर शौर्यजनेश्वरः अनुकूल शतावर्त पत्नी पद्मनिपेक्षणः पद्मनाभो अरविन्दाक्ष पद्मगर्भ शरीरभृत् मारुतिरुद्धो वृद्धात्मा महाक्षो गरुडध्वजः अधुलशर्भो भीम समयज्ञो हविर्हरिः सर्वलक्षण लक्षण्यो लक्ष्मीवान् सन्धिञ्जयः वीक्षणरोगितो मार्गो हेतुर्दामोदरसः महीधरो महाभागो वेगवान् अब्दाशनः उद्भाक्षोभनो देवश्रीगर्भ परमेश्वरः करणं कारणं कर्ता विकर्ता गग्नोगः व्यवसाय व्यवसाय संसार सन्दो ध्रुवः परर्ति परमस्पष्ट तुष्ट पुष्टस्वेक्षणः रामो विरामो वृदो मार्गो नेयो नेयो नेयः वीरशक्तिमदाश्रेषो धर्मो धर्मविदुत्तमः वैकुण्ठपुरुष प्राण प्राणद प्रणव पृथुः हिरण्यगर्भ शत्रुघ्न व्याप्तो वायुरथोक्षजः ऋतुसुदर्शन कलपरमेष्टि परिग्रह उग्र संवत्सरो विश्रामो विश्वदक्षिणः विस्तारसानुस्थानो प्रमाणं बीजमव्ययम् अर्थो नर्थो महाघोषो महाभोगो महावदनः अनिर्भिणः सविष्टोर्धर्मयुपो महामगः नक्षत्रनिमि नक्षत्रक्षम क्षम समीहनः यज्ञैण्डो मनीतज कृतशत्रं सदाङ्गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमं सुखसुखसुस्वसुखसुदसुर मनोहरो जितक्रोधो वीरबाहुर्विदारणः स्वामिनसौ शोव्यापी नैकात्मा नैककर्मकृत् वत्सरो वत्सरो वत्से रत्नगर्भोधनेश्वरः धर्मकृत् धर्मे सा सक्षरमक्षरम् अविज्ञाता सहस्राक्षुर्विदाता कृतलक्षणः कपस्तिनेमि सत्त्वस सिंहो बुधमहेश्वरः आदिदेवो महादेवो देवेशो देवभृद्गुरुः उत्तरोगोपदुर्गोप्ता ज्ञानगम्य पुरातनः शरीरभूतभृत्पोता कवीन्द्रो भूरिदक्षिणः सोमपोमृतव सोमपुरिजित् पुरुषोत्तमः विनयजय सत्यसन्धदाशः सत्वदाम्पतिः जीवो विनय दासाख्य मुकुन्दो मृतविक्रमः अम्बोनिन्द्रनन्दात्मा महोन्दिश्योऽन्तकः अजो महार्घ स्वभाव्यो जिदामित्र प्रमोदनः आनन्दो नन्दनो नन्द सत्यधर्म त्रिविक्रमः महर्षि कपिलाचार्य कृतज्ञो वेदिनी बद्रिः त्रिभद्रदशान्त्यक्षो महाशृङ्गकृतान्तकृत् महावराहो गोविन्द सुशयन कनकाङ्गदी गुह्यो गभीरो गभीर गुप्तचक्रगदाधरः वेदास्वङ्गो जित कृष्णधर वरुणो वर्णो वृक्षपुष्कराक्षो महामनाः भगवान् भगः आनन्दी वनमाली कलायुतः आदित्यो ज्योतिरादित्य शृङ्गति सप्तमः सुधन्वखण्ड परशुधारुणो द्रवणपदः त्रिवस्वितर्पदृक्व्यासो वाजस्पर्धयोनिजः त्रिसामसामग समं भिषकं भिषक सन्यासगच्छम शान्त निशा शान्तिपरायणं शुभाङ्ग शान्त शकुन्तकुपलेशयः गोहितो गोपितिर्गुप्त गोवृषभाक्षो वृषप्रियः अनिवर्ति निवृतात्मा संशय क्षमकृच्छवः श्रीवत्सवक्षा श्रीवास श्रीपति श्रीपदामरः श्रीदशीश श्रीनिवास श्रीनिधि श्रीविभावनः श्रीधर श्रीघर श्रेय श्रीमान् लोकत्रयाश्रयः स्वच्छ स्वङ्ग सदानन्दो नन्दिर्ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सद्गतिचन संशयः उदयनो सर्वदक्ष शूर नीश शाश्वत स्थिरः भूषयो भूषणो भूतिर्विशोकशोकनाशनः अर्चिष्मान् अर्चित कुम्भ विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरुद्ध प्रत्येक मुद विक्रमः कालनेमिनिः वीरशौरि शूरजनेश्वरः त्रिलोकात्मा त्रिलोकेश केशव केशिका हरिः कामदेव कामबाल कामिकान्तकृतागमः अनिर्देश वभूषण वीरो नन्दोदनञ्जयः ब्रह्मण्यो ब्रह्म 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 ब्रह्मवर्धनः ब्रह्म विब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः महाक्रमो महाकर्म महातेजो महोरगः महाक्रतुर्महायुज्वा महायज्ञो महाहविः स्तव्य सव्य प्रस्तुत स्तुति सुधरणप्रिय पूर्वपूरयिता पुण्यपुण्यकीर्ति निरामयः मनोजवस्तु वसुरित वसुप्रदः वसुप्रदो वासुदेव वसुर्वसुमनाहविः सद्गति सकृति सत्ता सद्बुद्धि सत्परायणः शूरसेनो दुःशश सन्निवास सुयामुनः भूतावस वासुदेव सर्वसु निलयो नरः तर्पः तर्पतु दुर्तो दुर्धरदपराजितः विश्वमूर्तिर्महामूर्ति दितमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्त शतमूर्तिशताननः एकोनैक सवका किं यत्तत् पदमनुत्तमं लोकबन्धुर्लोकनाथो मतो भक्तवत्सलः। सुवर्णवर्णो हेमागवराङ्गजगजागदी वीरकाभिषमशून्यकृता चिरचञ्चलः अमानी मानदो मानलोक सौमित्रलोकधृत् सुमेधामेध चोदने सत्यमेध धराधरः तेजो विश्वदुधिधर सर्वसचं प्रतापरः प्रग्रहो निग्रहो वेङ्गो नग शङ्खगदागर्जः चतुर्मुदे चतुर्बाहु चतुर्विभ चतुर्गतिः चतुरात्मा चतुर्बाहु चतुर्वेद विधेदपात् समावृतं निवृतात्मा दुर्जय दुर्दिक्रमः दुर्लभो दुर्गमो दुर्गो दुराव सुदरारिः शुभाङ्गलोक सारङ्ग सन्तु सन्तुवर्धनः इन्द्रकर्म महाकर्म कृतकर्म कृतागमः उद्भव सुन्दर सुन्दर नभसरोचनः अर्को वच सरशृङ्गी जयन्त सर्वविजयी सुवर्णबिन्दुरक्षोभ सर्ववागीश्वरेश्वरः महाकृतो महाकृतो महाबुधो महानिधिः कुमुद कुन्दर कुन्द पर्जन्य पावनो नरः अमृताश्वमृत उप सर्वज्ञ सर्वतोमुखः सुलभ सुब्रत सिद्ध शत्रुजि चतुर्थापनः नैरोधुम्बर श्वत चाणूनान्द्रनिषूदनः सहस्राक्षी सप्तजिह्वा सप्तैधा सप्तवाहनः अमूर्तिरनुकोचिन्त्यो भयकृत् भयनाशनः अनुप्रकटकशस्थूलो गुण निर्गुणो महान् अधृत सुधृत सस्वशद पारभृत्कद योगी योगीश सर्वकामदः आश्रमश्रवणक्षाम सुवर्णो वायुवाहनः तनुर्धरो धनुर्वेदो धनुर्धमिदातमः अपराजितो सर्वसखो नियन्ता नियमो यमः सत्त्व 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 धर्म पराक्रमः अभिप्राय प्रियावर्ग प्रियकृत प्रतिवर्धनः विकास गतिर्ज्योति सुरुजित् विभुः रविर्विरोचन सूर्य सविता रविरोचनः आनन्दोहुत बुद्भोक्ता सुगतो नैकजोग्रजः अनिर्विण्ण सदामर्षि लोकाधिष्ठानमद्भुतः सनार् सनातनतमः कपिल कपिरप्ययः स्वस्ति दस्वस्ति कृष्णस्ति स्वस्ति स्वस्ति दक्षिणः अरुद्रकुण्डली चक्रे विक्रमूर्जित शासनः शब्दाधिका शब्दसखा शिशिर शर्वरीकरः अक्रूरपेशरो दक्षिण क्षमणाम्बरः विद्योतम वीदभय पुण्यश्रवणकीर्तनः उत्तारणो दुष्कृतिः पुण्य स्वप्ननाशनः वीरकारक्षण सन्तो जीवन पर्यवस्थितः आनन्दरूपोऽनन्द श्रीजितपन्योर्भयापहः चतुरसो गभीरात्मा विदिशो व्यादिशो दिशः अनादिर्भुर्भो लक्ष्मी सूर्यारुचिराङ्गतः जन जन जन्मादिर्भीमो भीम पराक्रम आधारनिलयो दादा पुष्पास प्रजाग्रह ऊर्धग सप्तदाचार प्राणद प्रणव प्रणः प्रमाणं प्राणनिलय प्राण प्राणजीवनः तत्त्वं दत्त विधिकर्म जन्म मृदुजराधिकः पुर्भोस सरसा शब्द प्रपितामहः यज्ञेन परितज्ञ यज्ञं यज्ञवाहनः यज्ञं पृथग्न कृतज्ञ यज्ञं विज्ञान साधनः यज्ञादकृतः गुह्य अन्यानाद एव च ఆత్మయోని స్వయం చదో వైకాన సమగాయనగా దేవికి నందన శశి శిరీష పాపనాశనగా శంఖప్రణదకి చక్రీ శాంగ ధన్వ గదాద్రక యథాగంబాణి రక్షభ సర్వ ప్రాణాదక సర్వ ప్రణాదో నమ ఇది వనమాలి గది శంగి శంగి చక్రచనందిగి శ్రీమన్నారాయణ విష్ణు వాసుదేవ వృక్షదు వనమాలి గది శంగి శంగి చక్రచనందిగి శ్రీమన్నారాయణ విష్ణు వాసుదేవ వృక్షదు వనమాలి గది శంగి శంగి చక్రచనందిగి శ్రీమన్నారాయణ విష్ణు వాసుదేవ వృక్షదు శ్రీ వాసుదేవ వృక్షదో నమ ఇది इदं कीर्तनीयस्य केशवस्य महात्मनः नानासहस्रं दिव्यनामशेषेण प्रकीर्तं या इदं शृणुयानितं यश्चापि परिकीर्तयेत् नाशुभं प्राप्नुयात् किञ्चित् सोमुत्रे च मानवः वेदान्तको ब्राह्मणः क्षत्रियो विजयी भवेत् वैशोधनं समत्या सूत्रसुखमावाप्नुयात् धर्मार्थी प्राप्नुयात् धर्ममर्थार्थी चार्थमाप्नुयात् कामानवाप्नुयात् कामी प्रजार्थी चाप्नुयात् प्रजाः भक्तिमान्य सदोताय शुद्धिगतमानसः सहस्रं वासुदेवस्य नाम्नामेतत् प्रकीर्तयेत् यशः प्राप्नोति विपुलं याति प्राधानमेव च अजलां श्रेय प्राप्नोति श्रेय प्राप्नोति न भयङ्गोचिदाप्नोति वीरं तेजश्च विन्दति भवद्यनो गुदुदिमान् बलरूपगुणान्वितः रोगार्थं मुच्यते रोगात् बन्धो मुच्यते बन्धनात् भयान् भूतस्य मुच्येदापनापदः दुर्गानत्यदत्ताशु पुरुष पुरुषोत्तमं सुवनाम सहस्राणि वासुदेव श्री अमर्थ वासुदेव परायणः सर्वपाप विशुद्धात्मा यादि ब्रह्म सनातनं न वासुदेव भक्तानाम शुभं विद्यते क्वचित् चन्वं चन्द्राव्याधि भयनगोपजायते इमं सर्वमध्यानं सदावति समन्वितः विजेतात्मसुखशान्ति श्रीदधिस्मृतिकृतिभिः न क्रोधो न च मात्सर्य न लोभः न शुभावधिः भवन्तीकृत पुण्यानां भक्तानां पुरुषोत्तमे तौस्य चन्द्रार्क नक्षत्रकं दिशो दुर्महौदधिः वासुदेवस्य वीर्येण विदर्दानमात्मनः सहस्रासुर गन्धर्वं साक्षरराक्षसं जगदोषे वर्तते कृष्णस्य चराचरम् इन्द्रियाणि मनोबुद्धि सत्यं तेजोबलं धृतिः वासुदेवात्मनज्ञाः क्षेत्रं क्षेत्रमेव च सर्वागमनामाचार प्रदं परिकल्पते आचार प्रभु धर्मो धर्मस्य प्रभुरचितः ऋष्य पितरो देवा महाबुधनिताद्वा जग्म जग्मचतन जगन्नारायणोद्भवं योगज्ञानं तथा संज्ञं विद्याशिल्पतिकर्म च वेदशास्त्राणि विज्ञानं मेधः एको विष्णुम् अद्भुतं पृथक् त्रिलोक्यां व्यापक भूतात्मा भुक्त्या विजयव्यय इमं सर्वं भगवतो विष्णुव्यासेन कीर्तितं पठिते च पुरुष श्रेयं प्राप्नुसुखानि च विश्वेश्वरमचन्देव जगतः प्रभुमव्ययं भजन्ति ये पुष्कराक्ष नदयादिपराभव नदयादिपराभवो नम इति श्री अर्जुनोवाच पद्मपत्र विशालाक्ष पद्मनाभसुरोत्तम भक्तानां नृतनत्रादा भोजनार्दन श्री भगवानुवाच व्योम नाम सहस्रेण स्तोतुमिच्छति पाण्डव शोकमेघेन शोकेन सुदेवन संशय सुदेवन संशयो नम इति श्री व्यासोवाच वासुनाथस्य देवस्य वासुदेवं भुवनत्रयं सर्वभूतनिवासति वासुदेव नमस्तुते श्री वासुदेव नमस्तुतो नम इति श्री पार्वतीवाच केनोपायेन लघुना विष्णु नामसहस्रकं पठितेर् पण्डितान्यथा सोढुमिच्छां प्रभो श्री ईश्वरोवाच श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्य राम नाम वरान्ये श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्य राम नाम वरान्ये श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्य राम नाम वरान्ये श्रीराम नाम वरान्नो नम इति श्री ब्रह्मोवाच। नमो संदाय सहस्रमूर्ते सहस्रपादाय शिरोभागवे सहस्रनाम्ने पुरुषाय सहस्रकोटिकेदारे नमः। सहस्रकोटिकेदारे नमो नमः इति। श्री संजय उवाच यत्र योगेश्वर कृष्ण यत्र पार्थतनुतरः तत्र श्री विजयो बुधिर्ध्रुवा निधिर्मर्म। श्री भगवानुवाच अनन्या चिन्तयन्तो मां ये जनाः परिपासते तेषां नित्यभुक्तानां योगक्षेमं वहाम्यहं। परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्म संस्थापनार्थाय सम्भवामि युगे युगे। अर्थाभिषणशिवरातवेदा वर्तमानाः सत्कृतनारायण शतान्त्रं तु सुखिनो भवन्तु। कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यत् सकलं परस्मै नारायणाय समर्पयामि।